द्वादशस्कन्धः अथ चतुर्थोऽध्यायः। फोर्थ चैप्टर रागं कुण्डलवराळि। श्रीशुक उवाच कालस्ते परमान्वादिः द्विपरार्धावदन् नृप कथितो युगमानं च शृणु कल्पलयावपि चतुर्युगसहस्रं च ब्रह्मणो दिनमुच्यते सकल्पो यत्र मनवः चतुर्दश विशापते तदन्ते प्रलयस्तावान् ब्राह्मी रात्रिरुदाहृता त्रयो लोका इमे तत्र कल्पन्ते प्रलयाय हि एष नैमित्तिकः प्रोक्तः प्रलयो यत्र विश्वसृक् शेदेनन्दासनो विश्वम् आत्मसात् कृत्य चात्मभूः विपरार्धे प्रतिक्रान्ते ब्रह्मणः परमेष्टिनः तदा प्रकृतयः सप्त कल्पन्ते प्रलयाय वे एष प्राकृतिको राजन् प्रलयो यत्र लीयते आण्डकोशस्तु सङ्घातः विघात उपसादिते पर्जन्यः शतवर्षाणि भूभौ राजन्न वर्षति तदा निरन्नेहि अन्योन्यं भक्षमाणाः क्षुधार्दिताः क्षयं यास्यन्ति शनकैः कालेन उपधृतो प्रजाः सामुद्रं देहिकं भौमं रसं सामर्तको रविः रश्मिभिः पिबते घोरैः सर्वं नैव विमुञ्चति ततः संवर्तको वह्निः सङ्कर्षणमुखोत्थितः दहते अनिलवेगोत् शून्यान् भुविवरानथ उपर्यदस्तमन्ता च शिखाभिः वह्निसूर्ययोः दह्यमानं विभात्यण्डं दग्धगोमयपिण्डवत् ततः प्रचण्डपवनः वर्षाणाम् अधिकं शतं परः सामर्तको वाते धूम्रं कं रजसावृतं ततो मेघकुलान्यङ्ग चित्रवर्णानि अनेकशः शतं वर्षाणि वर्षन्ति ददन्तिरपसस्मनैः तत एकोदकं विश्वं ब्रह्माण्ड विवरान्तरं तदा भूमिर्गन्धगुणं कृतन्त्याप उदप्लव्ये कस्तगन्धा तु पृथिवी प्रलयत्वाय कल्पते अपां रसमतो तेजः तालीयन्ते तनीरसाः कसते तेजसो रूपं वायुः तद्रहितं तदा लीयते च अनिले तेजः वायुकं गसते गुणं सवे विशदिकं राजन्ने ततश्च नभसो गुणं शब्दं गसति भूतादिः नमस्तद् नभः तम् अनुलीयते तेजसैश्च इन्द्रियाण्यङ्गदेवा वैकारिको गुणैः महान् गसति अहङ्कारं गुणा सत्त्वादयश्चदम् ग्रसते व्याकृतं राजन् गुणान् कालेन चोदितं तस्य कालावयवैः परिणामादयो गुणाः अनादि अनन्तम् अव्यक्तं नित्यं कारणमव्ययम् न यत्र वाचो न मनो न सत्त्वं तमोरजो वा महदादयो मे न प्राणबुद्धीन्द्रिय देवता वा न सन्निवेशः खलु लोक कल्पः स्वप्नजागरन् सतत् सुषुप्तं सखं जलं भूरनिलोऽग्निरर्कः तं सुप्तवत् शून्यवद प्रतथ्यं तन्मूलभूतं पदम् आमनन्ति लयः प्राकृतिको ह्येष पुरुषा व्यक्तयोर्यदा शक्तयः सम्प्रलीयन्ते विवशा कालविकृताः बुद्धीन्द्रियार्थरूपेण ज्ञानं भाति तदाश्रयम् विषत्वाव्यतिकारेभ्यः आद्यन्तवदवस्तु यत् दीपश्चक्षुश्च रूपं च ज्योतिषो न पृथक् भवेत् एवं धीखानि मात्राश्च न स्युः अन्यतमादृतात् बुद्धेर्जागरन् स्वप्नः सुषुप्तिरिति चोच्यते मायामात्रमिदं राजन् नानात्वं प्रत्यगात्मनि यथा जलधरा व्योम्नि भवन्ति न भवन्ति च ब्रह्मणीदं तथा विश्वम् अवयव्युदयाप्ययात् सत्यं हि अवयवः प्रोक्तः सर्वावयविनामिह विनार्थेन प्रतीयेरन्न पटसि एवाङ्गतन्तवः यत् समानीय विशेषाभ्याम् उपलभ्येत सम्भ्रमः अन्योन्यापश्रयात् सर्वम् आद्यन्तवदवस्तु यत् विकारः क्यायमानोऽपि प्रत्यगात् मानमन्तरात् न निरूप्येत्यरुणपि स्यात् चेचित् सम आत्मवत् न हि सत्यस्य नानत्वाम् अविद्वान् यदि मन्यसे नानात्वं छिद्रयोर्यद्वत् ज्योतिषो वातयोरिव यथा हिरण्यं बहुधा समीयते त्रिभिक्रियाभिः वर्त्मसु एवं वचोभिः भगवान् अधोक्षजः व्याख्यायते लौकिकवैदिकैर्जनैः यथा गणोऽर्कप्रभवोऽर्कदर्शितः
अर्कांशभूतस्य च चक्षुषस्तमः एवं तु अहं ब्रह्मगुणस्तदीक्षतः ब्रह्मांशकस्यात्मन आत्मबन्धनः गणो यदार्कप्रभवो विदीर्यते चक्षुस्वरूपं रविम् ईक्षते तदा यदा हि अहङ्कार उपाधिरत्मनः जिज्ञासया नश्यति तर्हि अनुस्मरेत् यदैवमेतेन विवेकहेतिना मया अहङ्करणात्मबन्धनम् चित्वा च्युतात्मानुभवो चित्वाच्युतात्मानुभवो मतिष्ठते तमाहुरात्यन्तिकम् अङ्गसम्प्लवम् नित्यदा सर्वभूतानां ब्रह्मादीना परन्तप उत्पत्तिः प्रलयावेगे सुष्पक्याः सम्प्रचक्षते कालस्रोतो जनिवेनाशु क्रियमाणस्य नित्यदा परिणामिनामवस्थास्था जन्म प्रलय हेतवः अनादि अंतवतानेन कालेन ईश्वर मूर्तिना अवस्थानैव दृश्यन्ते वियति ज्योतिषाविव नित्यो नैमित्तिकश्चैव तथा प्रकृतिको लयः आत्यन्तिकश्च कथितः कालस्य गतिरीदृशी एता कुरु श्रेष्ठ जगद्विधातुः नारायणस्य अखिल सत्त्वधाम्नः लीलाकथास्ते कथिता समासदः कास्त्रेण नाजोऽपि अभिधातुमीशः संसार सिन्धुमति दुस्तर मुक्तितिष्ठः नान्यप्लवो भगवतः पुरुषोत्तमस्य लीलाकथा रस निषेवनमन्तरेण पुंसो भवेत् विविध दुःखदवार्तितस्य पुराण संहिता वेदां ऋषिः नारायणोऽव्ययः नारदाय पुरा प्राह कृष्णद्वैपायनाय सः स वै मह्यं महाराज भगवान् बालरायणः इमां भागवतीं प्रीतः संहितां वेद संहिताम् एतां वक्षत्यसौ सूत शिभ्यो नैमिषालये दीर्घसत्रे कुरु श्रेष्ठ संपृष्टः शौनकादिभिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे चतुर्थोऽध्यायः। श्री हरये नमः। श्री हरये नमः। श्री हरये नमः। गोपिका जीवनस्मरणं गोविंदा गोविंदा। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।